नाम्याः नद्यश्रीनाम्याः सह कुटुम्बानां पुनमशिलगोत्रोद्भवस्य कृष्णमूर्ति नामधेयस्य महालक्ष्मी नाम्याः रंजित कुमार नामधेयस्य गौरी नाम्याः शिवनारायण नामधेयस्य कार्तिक राम कुमार नामधेयस्य कृष्णवेणी नाम्याः सन्नदौ ललितापीठ समस्त देवता ब्राह्मण हरिहर गुरुजन सन्नदौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्ठ संवत्सराणां मध्ये स्वस्थ श्रीमंगलकरः विश्वावसुनाम संवत्सरे दक्षिणायने शरत् ऋतौ आश्वेन मासे शुक्लपक्षे चतुर्थ्यां तिथौ वासरः वासरस्तु इदानीं बृहस्पतिवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गणविशेषण विशिष्टायाम् अस्यां शुभतिथौ गोत्रोद्भवस्य पद्मश्री गोत्रोद्भवस्य राममोहन नामधेयस्य शैलजानाम्याः అంచులు నిలువగను వేదములేశ్వర గొలుసుగను